अथ त्रयोदशोऽध्यायः। इन्द्र उवाच साहसं कृतवान् राजा पूर्वं यत्कथितोमकः वरुणाय प्रतिज्ञातः पुत्रं कृत्वा पशुं प्रियं गते त्वयि पिता पुत्रं बद्ध्वा यूपे अग्रणः पुनः पशुं कृत्वा महाबुद्धे वदिष्यति व्यतातुरः इत्थं निषिद्धः तत्पुत्रः शक्रेण अमिततेजसा स्थितः तत्रैव मायेशी मायया मोहितो भृशं यदा पुनः पुनः श्रुत्वा पितरं रोगपीडितं गमनाय मतिं चक्रे तदा इन्द्रः प्रत्यषेधयत् हरिश्चन्द्रः अतिदुःखार्थः प्रपच्छ गुरुम् अन्तिके स्थितं वसिष्ठम् एकान्ते सर्वज्ञं हिततत्परं राजोवाच भगवन् किं करोमि अद्य कातरो अस्मि व्यताकुलः त्राहि मां दुःखमनसं महाव्याधिभयातुरं वसिष्ठ उवाच शृणु राजन् उपायः अस्ति रोगनाशं प्रति स्तुतः 13 विधाः पुत्राः कथिताः धर्मसङ्ग्रहे तस्मात् क्रीतं सुतं कृत्वा यजस्व मकम् उत्तमं द्रव्यं दत्त्वा यथा उद्दिष्टम् आनयस्व द्विजोत्तमम् एवं कृते मके भूप रोगनाशकः भविष्यति वरुणो अपि प्रसन्नात्मा भविष्यति यथा सुखं व्यास उवाच इति तस्य वचः श्रुत्वा राजा प्रोवाच मन्त्रिणम् अन्वेषय महाबुद्धे विषयेषु यत्नतः कदाचित् कः अपि लोभार्थी ददाति स्वसुतं पिता समानय धनं दत्त्वा यावत् प्रार्थयते अपि असौ सर्वथा एव सम् आनेयः यज्ञार्थे द्विजबालकः न कार्या कृपणा बुद्धिः त्वया मत्कार्य हेतवे प्रार्थनीयः त्वया पुत्रः कस्यचित् द्विजवादिनः द्रव्येण देहि यज्ञार्थं कर्तव्यः असौ पशुः किल इति संजोदितः तेन सचिवः कार्यहेतवे अन्वेषयामास पुरे ग्रामे ग्रामे गृहे गृहे एवम् अन्वेषतः तस्य विषये कश्चित् आतुरः निर्धनः त्रिसुतः च आसीत् अजीगर्त इति नामतः तस्य पुत्रं शुनशेपं मध्यमं मन्त्रिसत्तम आनयामास दत्त्वा अर्थं प्रार्थितं यद्धनं तदा सम् आनीय शुनश्चेपं सचिवः कार्यतत्परः राज्ञे निवेदयामास पशुयोग्यं द्विज आत्मजम् राजा अतिमुदितः तेन विप्रान् आनीय सर्वतः कारयामास संवारान् यज्ञार्थं वेदवित्तमान् प्रारब्धे तु मके तत्र विश्वामित्रः महामुनिः बद्धं दृष्ट्वा शुनशेपं निशिषेध नृपं तदा राजन् मा साहसं कार्षीः मुञ्च येनं द्विजबालकं प्रार्थयामि अहम् आयुष्मान् सुखं ते अद्य भविष्यति क्रन्दति अयं शुनशेपः करुणा मां दुनोति अपि दयावान् भव राजेन्द्र कुरु मे वचनं नृप परदेहस्य रक्षायै स्वदेहं ये दयापराः ददति क्षत्रियाः पूर्वं स्वर्गकामाः शुचिव्रताः त्वं स्वदेहस्य रक्षार्थं हंसि द्विजसुतं बलात् पापं मा कुरु राजेन्द्र दयावान् भव बालके सर्वेषां सदृशी प्रीतिः देहे वेत्सि स्वयं नृप मुञ्च येनं बालकं तस्मात् प्रमाणं यदि मे वचः व्यासोवाच अनादृत्य च तद्वाक्यं राजा दुःख आतुरः भृशं न मुमोच मुनिः तस्मै चुकोप अतीव तापसः उपदेशं ददौ तस्मै शुनशेपाय कौशिकः मन्त्रं पार्श्वधरस्य अथ दयावान् वेदवित्तमः शुनशेपः अपि तं मन्त्रम् असकृद् वदकर्षितः प्लुतस्वरेण चुक्रोश संस्मरन् वरुणं वृषं सुवन्तं मुनिपुत्रं तं ज्ञात्वा वै यादसाम्पतिः तत्र आगत्य शुनशेपं मुमोच करुणा अर्णवः रोगहीनं नृपं कृत्वा वरुणः स्वगृहं ययौ विश्वामित्रस्तु तं पुत्रं कृतवान् मोचितं मृतेः न कृतं वचनं राज्ञा कौशिकस्य महात्मनः रोषं ददार मनसा राजोपरि स गादिजः एकस्मिन् समये राजा हयारूढः वनं गतः सूकरं हन्तु कामस्तु मध्याह्ने कौशिकी तटे वृद्ध ब्राह्मणवेषेण विश्वामित्रेण वञ्चितः सर्वस्वं प्रार्थितं तस्य गृहीतं राज्यमद्भुतं पीडितः असौ हरिश्चन्द्रः यजमानः यतो भृशं वसिष्ठः कौशिकं प्राह वने प्राप्तं यदृच्छया क्षत्रिय अधम दुर्बुद्धे वृथा ब्राह्मणवेषभृत् बक धर्मभृता किं त्वं गर्वं वहसि दाम्भिका कस्मात् त्वया नृपश्रेष्ठः यजमानः ममापि असौ अपराधं विना जाल्म गमितः दुःखम् अद्भुतं बकध्यानपरः यस्मात् तस्मात् त्वं वै बको भव इति शब्दः वसिष्ठेन कौशिकः प्राह तं पुनः त्वम् अपि आडीः भव आयुष्मान् बको अहं यावदेव हि व्यासोवाच एवं परस्परं दत्त्वा शापं तौ
क्रोधपीडितौ अण्डजौ तरसा जातौ सरसि आडिकबकौ मुनि एकस्मिन् पादपे नीडं कृत्वा असौ बकरूपभाग् विश्वामित्रः स्थितः तत्र दिव्ये सरसि मानसे अन्यस्मिन् पादपे कृत्वा वसिष्ठः नीडम् उत्तमम् आडिरूपधरः तस्थौ अन्योन्यं द्वेषतत्परौ दिने दिने तौ संग्रामं चक्रतुः क्रोधसंयुतौ दुःखदं सर्वलोकानां क्रन्दमानौ उभौ भृशं चञ्चुपक्षप्रहारैस्तु नख आघातैः परस्परं जग्नतु रुधिरक्लिन्नौ पुष्पितौ इव किंशुकौ एवं बहूनि वर्षाणि पक्षिरूपधरौ मुनि स्थितौ तत्र महाराज शापपाशेन यन्त्रितौ राजोवाच कथं मुक्तौ मुनिश्रेष्ठौ शापात् वसिष्ठकौशिकौ तन्मम आचक्ष्व विप्रश्ये परं कौतूहलं हि मे व्यासोवाच युध्यमानौ उभौ दृष्ट्वा ब्रह्मा लोकपितामहः तत्र आजगाम अनिमिषैः वृतः सर्वैः दयापरैः तौ आश्वास्य जगत्कर्ता युद्धतः विनिवार्य च शापं सम्मोचयामास तयोः क्षिप्तं परस्परं ततो जग्मुः सुराः सर्वे स्वानि दिश्यानि पद्मभूः सत्यलोकं जगाम आशु हंसारूढः प्रतापवान् विश्वामित्रः अपि अगातूर्णं वसिष्ठः स्व आश्रमं गतः मितः स्नेहं ततः कृत्वा प्रजापति उपदेशतः मैत्रा वरुणिना अपि एवं कृतं युद्धम् अकारणं कौशिकेन समम्भूप दुःखदं च परस्परम् को नाम मानवः लोके देवः वा दानवो अपि वा अहङ्कारजयं कृत्वा सर्वदा सुखभाग् भवेत् तस्मात् राजन् चित्तशुद्धिः महताम् अपि दुर्लभा यत्नेन साधनीया सा तद्विहीनं निरर्थकं तीर्थं दानं तपत्सत्यं यत्किञ्चित् धर्मसाधनं श्रद्धा अत्र त्रिविधा प्रोक्ता सात्विकी राजसी तथा तामसी सर्वदेहेषु देहिनां धर्मकर्मसु सात्विकी दुर्लभा लोके यथा उक्तफलदा सदा तद अर्धफलदा प्रोक्ता राजसी विधिसंयुता तामसी तो अपला राजन् न तु कीर्तिकरी पुनः कामक्रोध अभिभूतानां जनानां नृपसत्तम वासनारहितं कृत्वा तच्चित्तं श्रवणादिना तीर्थादिषु वसेत् नित्यं देवी पूजनतत्परः देवीनामपि वचसा गृह्णन् तस्याः गुणान् स्तुवन् ध्यायन् तस्याः पदाम्बोजं कलिदोषभयार्दितः एवं तु कुर्वतः तस्य न कदाचित् कलेः भयम् अनायासेन संसारान् मुच्यते पातकी जनः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे आडीभगयुद्धवर्णनसहितं देवी महात्म्यवर्णनं नाम त्रयोदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।